रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः तृतीयः पाठः स्वावलम्बनम् संख्या वाचि शब्दाः तद् एतद् शब्दौ च कृष्णमूर्तिः श्रीकण्ठश्च मित्रे आस्ताम् श्रीकण्ठस्य पिता समृद्धः आसीत् अतः तस्य भवने सर्वविधानि सुखसाधनानि आसन् तस्मिन् विशाले भवने चत्वारिंशत् स्तम्भाः आसन् तस्य अष्टादश प्रकोष्ठेषु पञ्चाशत् गवाक्षाः चतुश्चत्वारिंशत् द्वाराणि षट्त्रिंशत् विद्युद्व्यजनानि च आसन् तत्र दशसेवकाः निरन्तरं कार्यं कुर्वन्ति स्म परं कृष्णमूर्तेः मातापिता च निर्धनौ कृषकदम्पती तस्य गृहम् आडम्बरविहीनं साधारणञ्च आसीत् एकदा श्रीकण्ठः तेन सह प्रातः नववादने तस्य गृहम् अगच्छत् तत्र कृष्णमूर्तिः तस्य मातापिता च स्वशक्त्या श्रीकण्ठस्य आतिथ्यम् अकुर्वन् एतद् दृष्ट्वा श्रीकण्ठः अकथयत् मित्र अहं भवतां सत्कारेण सन्तुष्टोऽस्मि केवलम् इदमेव मम दुःखं यत् तव गृहे एकोऽपि भृत्यः नास्ति मम सत्काराय भवतां बहु कष्टं जातं मम गृहे तु बहवः कर्मकराः सन्ति तदा कृष्णमूर्तिः अवदत् मित्र ममापि अष्टौ कर्मकराः सन्ति ते च द्वौ पादौ द्वौ हस्तौ द्वे नेत्रे द्वे श्रोत्रे इति एते प्रतिक्षणं मम सहायकाः किन्तु तव भृत्याः सदैव सर्वत्र च उपस्थिताः भवितुं न शक्नुवन्ति त्वं तु स्वकार्याय भृत्याधीनः यदा यदा ते अनुपस्थिताः तदा तदा त्वं कष्टम् अनुभवसि स्वावलम्बने तु सर्वदा सुखमेव न कदापि कष्टं भवति श्रीकण्ठः अवदत् मित्र तव वचनानि श्रुत्वा मम मनसि महती प्रसन्नता जाता अधुना अहमपि स्वकार्याणि स्वयमेव कर्तुम् इच्छामि भवतु सार्धद्वादशवादनमिदं साम्प्रतं गृहं चलामि शब्दार्थाः समृद्धः धनी चत्वारिंशत् चालीस अष्टादश अठारह प्रकोष्ठेषु कमरों में पंचाशत् पचास गवाक्षाः खिड़कियां चतुश्चत्वारिंशत् चवालीस षट्त्रिंशत् छत्तीस कृषक दंपति किसान पति पत्नी आतिथ्यम अतिथि सत्कार कर्मकरह काम करने वाला भवताम आपके भृत्यः नौकर सेवक शक्नुवन्ति सकते हैं सार्ध द्वादश वादनम साढ़े बारह बजे सांप्रतम अभी उच्चारणम कुरुत विंशतिः त्रिंशत् चत्वारिंशत् द्वाविंशतिः द्वात्रिंशत् द्विचत्वारिंशत् चतुर्विंशति त्रयस्त्रिंशत् त्रयश्चत्वारिंशत् पञ्चविंशति चतुस्त्रिंशत् चतुश्चत्वारिंशत् अष्टविंशति
अष्टत्रिंशत् सप्तचत्वारिंशत् नवविंशतिः नवत्रिंशत् पञ्चाशत्।